अथ 37 सर्गः। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना हनूमन्तम् स्थितम् पार्श्वे वचनम् चेदमब्रवीत्। महेन्द्र हिमवद्विन्ध्य कैलासशिखरेषु च मन्दरे पाण्डुशिखरे पञ्चशैलेषु ये स्थिताः तरुणादित्यवर्णेषु भ्राजमानेषु नित्यशः पर्वतेषु समुद्रान्ते पश्चिमस्याम् तु ये दिशि आदित्यभवने चैव गिरौ सन्ध्याभ्रसन्निभे पद्माचलवनम् भीमाः संश्रिता हरिपुङ्गवाः अञ्जनाम्बुदसङ्काशाः कुञ्जरेन्द्रमहौजसः अञ्जने पर्वते चैव ये वसन्ति प्लवङ्गमाः महाशैलगुहावासा वानराः कनकप्रभाः मेरुपार्श्वगताश्चैव ये च धूम्रगिरिम् श्रिताः तरुणादित्यवर्णाश्च पर्वते ये महारुणे पिबन्तो मधुमैरेयम् भीमवेगाः प्लवङ्गमाः वनेषु च सुरम्येषु सुगन्धिषु महत्सु च तापसाश्रमरम्येषु वनान्तेषु समन्ततः तांस्त्वमानय क्षिप्रम् पृथिव्याम् सर्ववानरान् सामदानादिभिः कल्पैर्वानरैर्वेगवत्तरैः प्रेषिताः प्रथमम् ये च मया ज्ञाता महाजवाः त्वरणार्थम् तु भूयस्त्वम् सम्प्रेषय हरीश्वरान् ये प्रसक्ताश्च कामेषु दीर्घसूत्राश्च वानराः इहानयस्वतान् शीघ्रम् सर्वानेव कपीश्वरान् अहोभिर्दशभिर्ये च नागच्छन्ति ममाज्ञया हन्तव्यास्ते दुरात्मानो राजशासनदूषकाः शतान्यथ सहस्राणि कोट्यश्च मम शासनात् प्रयान्तु कपिसिंहानाम् निदेशे मम ये स्थिताः मेघपर्वतसङ्काशाश्छादयन्त इवाम्बरम् घोररूपाः कपिश्रेष्ठा यान्तु मच्छासनादितः ते गतिज्ञागतिम् गत्वा पृथिव्याम् सर्ववानराः आनयन्तु हरीन् सर्वान् त्वरिताः शासनान् मम तस्य वानरराजस्य श्रुत्वा वायुसुतो वचः दिक्षु सर्वासु विक्रान्तान् प्रेषयामास वानरान् ते पदम् विष्णुविक्रान्तम् पतत्रिज्योतिरध्वगाः प्रयाताः प्रहिता राज्ञा हरयस्तु क्षणेन वै ते समुद्रेषु गिरिषु वनेषु च सरस्सु च वानरान् सर्वान् रामहेतोरचोदयन् मृत्युकालोपमस्याज्ञाम् राजराजस्य वानराः सुग्रीवस्याययुः श्रुत्वा सुग्रीवभयशङ्किताः ततस्तेऽञ्जनसङ्काशा गिरेस्तस्मान्महाबलाः 3 कोट्यः प्लवङ्गानाम् निर्ययुर्यत्र राघवः अस्तम् गच्छति यत्रार्कस्तस्मिन् गिरिवरे रताः सन्तप्तहेमवर्णाभास्तस्मात् कोट्यो दशच्युताः कैलासशिखरेभ्यश्च सिंहकेसरवर्चसा ततः कोटिसहस्राणि वानराणाम् समागमन् फलमूलेन जीवन्तो हिमवन्तमुपाश्रिताः तेषाम् कोटिसहस्राणाम् सहस्रम् समवर्तत अङ्गारकसमानानाम् भीमानाम् भीमकर्मणाम् विन्ध्याद्वानरकोटीनाम् सहस्राण्यपतन् द्रुतम् क्षीरोदवेलानिलयास्तमालवनवासिनः नारिकेलाशनाश्चैव तेषाम् सङ्ख्या न विद्यते वनेभ्यो गह्वरेभ्यश्च सरिद्भ्यश्च महाबलाः आगच्छद्वानरीसेना पिबन्तीव दिवाकरम् ये तु त्वारयितुम् याता वानराः सर्ववानरान् ते वीराहिमवच्छैले ददृशस्तम् महाद्रुमम् तस्मिन् गिरिवरे पुण्ये यज्ञो माहेश्वरः पुरा सर्वदेवमनस्तोषो बभूव सुमनोरमः अन्ननिस्यन्दजातानि मूलानि च फलानि च अमृतस्वादुकल्पानि ददृशुस्तत्र वानराः तदन्नसम्भवम् दिव्यम् फलमूलम् मनोहरम् यः कश्चित् सकृदश्नाति मासम् भवति तर्पितः तानि मूलानि दिव्यानि फलानि च फलाशनाः
औषधानि च दिव्यानि जगृहुर्हरिपुङ्गवाः तस्माच्च यज्ञायतनात् पुष्पाणि सुरभीणि च आनिन्युर्वाणरा गत्वा सुग्रीवप्रियकारणात् ते तु सर्वे हरिवराः पृथिव्याम् सर्ववानरान् सञ्चोदयित्वा त्वरितम् यूथानाम् जग्मुरग्रतः ते तु तेन मुहूर्तेन कपयः शीघ्रचारिणः किष्किन्धाम् त्वरया प्राप्ताः सुग्रीवो यत्र वानरः ते गृहीत्वौषधीः सर्वाः फलमूलम् च वानराः तम् प्रतिग्राहयामासुर्वचनम् चेदमब्रुवन् सर्वे परिसृताः शैलाः सरितश्च वनानि च पृथिव्याम् वानराः सर्वे शासनादुपयान्ति ते एवम् श्रुत्वा ततो हृष्टः सुग्रीवः प्लवगाधिपः प्रतिजग्राह च प्रीतस्तेषाम् सर्वमुपायनम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 37 सर्गः।